ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 19 श्लोक 2। पितुः सिसृक्षा निरतस्य शासनात् पितुः सिसृक्षा निरतस्य शासनात् पितुः सिसृक्षा निरतस्य शासनात् भवत् तपस्या अभिरता दश अपि ते भवत् तपस्या अभिरता दश अपि ते भवत् तपस्याभिरता दशापि ते भवत् तपस्याभिरता दशापि ते पितुः सिसृक्षा निरतस्य शासनात् भवत् तपस्याभिरता दशापि ते पितुः सिसृक्षा निरतस्य शासनात् भवत् तपस्याभिरता दशापि ते पयोनिधिं पश्चिमम् एत्य पयोनिधिं पश्चिमम् एत्य पयोनिधिं पश्चिममेत्य पयोनिधिं पश्चिममेत्य तत्तटे पयोनिधिं पश्चिममेत्य तत्तटे पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुः मनोहरं सरोवरं सन्ददृशुर्मनोहरं पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं पितुः सिसृक्षा निरतस्य शासनात् भवत् तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं पितुः सिसृक्षा निरतस्य शासनात् भवत् तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं पितुः सिसृक्षा निरतस्य शासनात् भवत् तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं पितुः सिसृक्षा निरतस्य शासनात् भवत् तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम्।